श्रीगुरुभ्यो नमः। एकं वाक्यं ह्यस्तनपाठे किञ्चित् सन्देहेन उक्तं, तत् पुनः वदामि। मायायाः प्रतिपादकं वाक्यं पश्यन्तु। शृणु यथा नोच्यते इत्यारभ्य अस्ति। सर्वज्ञस्य ईश्वरस्य आत्मभूते इव अविद्याकल्पिते नामरूपे तत्त्वान्यत्वाभ्याम् अनिर्वचनीये संसारप्रपञ्च बीजभूते सर्वज्ञस्य ईश्वरस्य मायाशक्तिः प्रकृतिरिति च श्रुतिस्मृत्योः अभिलप्येते इति अस्ति। अत्र नामरूपे एव मायाशक्तिरित्यभिलप्येते इति मुख्यः अन्वयः। नामरूपे एव कथम् इत्युक्ते व्याकृतावस्थायां न, किन्तु अव्याकृतावस्थापन्ने नामरूपे एव माया इति ईश्वरस्य मायाशक्तिः इति आख्यायते। अव्याकृते इत्यस्य अर्थः कः? सूक्ष्मरूपेण स्थिते इति अर्थो भवति। सूक्ष्मरूपं नाम तर्हि किञ्चित् कल्पनीयम् इति आयाति। नामरूपयोः इदानीं स्थूलरूपेण उपलभ्यमानयोः व्याकरणात् पूर्वं, सृष्टेः पूर्वम् अवश्यं किञ्चित् सूक्ष्मं स्वरूपम् अङ्गीकर्तव्यम् इति भविष्यति। सूक्ष्मं स्वरूपं नाम किं? तस्य व्याख्यानं कीदृशं भवति इत्युक्ते कारणतादात्म्यापन्नं रूपं सूक्ष्मरूपम् इति। तर्हि कारणरूपम् इति अन्ततो गत्वा भविष्यति। तच्च परिणामिकारणं वक्तव्यं। तथा च अन्ततो गत्वा नामरूपे एव यदात्मना स्थिते सृष्टेः प्रागवस्थायां भवतः तदेव स्वरूपम् अविद्या माया इति उच्यते इति। अविद्या इति न, माया इति उच्यते। परमेश्वरस्य शक्तिः यत्तादात्म्यापन्ने भवतः नामरूपे तद् माया इति अन्ततो गत्वा वाक्यतात्पर्यं तिष्ठति। नामरूपे तत्त्वान्यत्वाभ्याम् अनिर्वचनीये संसारबीजभूते सर्वज्ञस्य ईश्वरस्य मायाशक्तिः। नामरूपे एव मायाशक्तिः संसारबीजभूतभावेन स्थिते मायाशक्तिः इति श्रुतिस्मृत्योः अभिलप्येते। अविद्याकल्पिते इति एकः शब्दः अस्ति। सर्वज्ञस्य ईश्वरस्य आत्मभूते इव इति किमर्थम् उक्तं? वास्तविकं तादात्म्यं नास्ति, किन्तु आरोपितमेव तादात्म्यम् इति सूचयितुम् इव शब्दः। अविद्याकल्पिते इत्यनेन, अविद्याकल्पितत्वं नाम तत्र मायाविद्ययोः भेदवादे इदं वाक्यं सम्यक् योजयितुं शक्यते। यतोहि अविद्या जीवीया, माया तु ईश्वरस्य। मायाविद्ययोः भेदवादः इति अस्ति किल, तं पक्षमादाय उक्तम् इति स्वीकारे कोऽपि क्लेशो नास्ति। जीवीय अविद्यया कल्पिते इति। एवञ्च जीवीय अविद्यायां निवृत्तायां ईश्वरस्य माया नास्ति, तं प्रति आवारिका माया नास्त्येव इत्येव। तथा ईश्वरस्य माया निवृत्तौ अस्माभिः किं कर्तव्यम् इत्युक्ते स्वकीय अविद्या निवर्तिते चेत् पर्याप्तम् इति भविष्यति। तद् इष्टापत्तिरेव, तथैव भवतु। एवञ्च अविद्या इति जीवस्य वर्तते, माया इति ईश्वरस्य वर्तते। एवं व्यवहारः अस्ति किल, तं पक्षमादाय इदं सम्यक् योजयितुं शक्यते। अविद्या जीवीय अविद्या कल्पिते नामरूपे इति। अभेदपक्षेपि, मायाविद्ययोः अभेदपक्षेपि अविद्या इति का उच्यते? पदार्थः एक एव यद्यपि, तथापि जीवे विद्यमानत्वेन रूपेण अविद्या इति व्यवहारः। ईश्वरशक्तित्वेन माया इति व्यवहारः एकस्यैव पदार्थस्य इति मायाविद्ययोर् अभेदपक्षे व्याख्यानं कर्तुं शक्यते। तावदेव। तत्र तदपेक्षया अन्यत् किमपि वक्तव्यं नास्ति। इदानीम् अग्रे अधिकरणस्य अवशिष्टभागे गच्छामः। तत्र इतः परम् अवशिष्टभागः किमर्थं भवति इत्युक्ते सत्कार्यवादस्य समर्थनाय इति वक्तव्यं। वस्तुगत्या सत्कार्यवादं समर्थयिष्यामि इति रीत्या सूत्रकारो न प्रवर्तते।
साङ्ख्याः यथा सत्कार्यवादं समर्थयितुमेव प्रवृत्ताः भवन्ति तथा सत्कार्यवादसमर्थनाय सूत्रकारस्य प्रवृत्तिर्न किन्तु कार्यकारणयोस्तादात्म्यसमर्थनाय तादात्म्यसमर्थनं कृतं चेत् अवश्यं सत्कार्यवादोऽपि अङ्गीकृतो भवति तावदेव। कार्यकारणयोस्तादात्म्यं तु इदानीं समर्थनीयं। तत् किमर्थं समर्थनीयम् इति विचार्यमाणे अन्यथा पूर्वोक्तं मिथ्यात्वलक्षणं तन्न सिद्ध्यति इत्येव। मिथ्यात्वलक्षणस्य समर्थनायैव अग्रे कार्यकारणयोस्तादात्म्यं समर्थ्यते। तादात्म्येन अध्यस्तम् इति उक्त्वा मिथ्या इति वक्तव्यम्। एवञ्च अग्रिमाणि सर्वाण्यपि सूत्राणि एतदर्थान्येव अस्मिन् अधिकरणे तथा। तदनन्यत्वम् आरम्भणशब्दादिभ्यः इत्यनेन वक्तव्यांशः उक्तः। इतः परम् अवशिष्टानि सर्वाणि सूत्राणि तस्यैव एकांशस्य समर्थनाय तादात्म्यनिरूपणाय कार्यकारणयोस्तादात्म्यनिरूपणाय आगतानि सूत्राणि। पश्यन्तु भावे च उपलब्धेः सत्त्वाच्च आवरस्य असद्व्यपदेशान्नेति चेन्न धर्मान्तरेण वाक्यशेषात् युक्तेः शब्दान्तराच्च पटवच्च यथा प्राणादिः एवं खलु पटवच्च यथा प्राणादिः एवं सर्वाणि सूत्राणि एतदर्थान्येव। सर्वेषां सूत्राणाम् अयमेव विषयः कार्यकारणयोस्तादात्म्यम् इति। अस्तु तत् किमर्थम् इदानीं समर्थनीयम् इति शङ्का। तदा वक्तव्यं मया उक्तमेव मिथ्यात्वलक्षणसमर्थनाय इति। अस्तु मिथ्यात्वलक्षणस्य समर्थनाय इदं कथम् उपयुज्यते इति चेत् तदनन्यत्वम् इति पूर्वमुक्तं। तदनन्यत्वं नाम अन्यत्वेन अभावः, अन्यत्वेन नास्ति इत्येवं सिद्धः यः अभावः इदमेव तदनन्यत्वं। कारणान्यत्वेन कार्यं नास्ति इति तत्र लभ्यते। कार्यं कारणमित्यपि लक्षणे न प्रवेशितं। तच्छब्देन कारणं गृह्यते, वस्तुगत्या यत् कारणं तद् गृह्यते चेत् तदन्यत्वेन नास्ति तावदेव। तदन्यत्वेन नास्ति इत्येव लभ्यते। तर्हि असत्त्वमपि स्यात् इति आयाति। अन्यत्वेन नास्ति इत्युक्ते इदं शशशृङ्गस्यापि तुल्यम् अतिव्याप्तिः। शशशृङ्गादौ असत्सु पदार्थेषु असत्सु अतिव्याप्तिः, असत्य अतिव्याप्तिः लक्षणस्य एवं किल। अन्यत्वेन अभावः तेषामपि वर्तते, असतामपि अन्यत्वेन अभावः वर्तते। अस्तु अन्यत्वेन अभावः इति किमर्थं सर्वथा अभावः अस्ति खलु तेषाम् इति प्रष्टुं शक्यते। तदस्तु सर्वथा अभावे सति अन्यत्वेन अभावोऽपि अस्त्येव। सर्वथा तेषाम् अभावे स्वीक्रियमाणे अन्यत्वेन अभावः अस्त्येव। एवञ्च तदनन्यत्वमात्रं मिथ्यात्वम् इति यदि उच्येत तर्हि असति अतिव्याप्तिः इति सारः। तां वारयितुं किं कर्तव्यं? तादात्म्यं निवेशनीयं। यथा अद्वैतसिद्धौ मिथ्यात्वलक्षणेषु सर्वत्र असति अतिव्याप्तिवारणाय सत्तादात्म्यम् एवं निवेश्यते खलु। अवश्यं निवेश्यते। तद्वदेव अत्रापि तदनन्यत्वे सति तत्तादात्म्यम् इति लक्षणं वक्तव्यं। तदनन्यत्वे सति तत्तादात्म्यम् इति। एवञ्च लक्षणे यः द्वितीयांशः तत्तादात्म्यमित्यंशः स तु विशिष्य समर्थनीयो वर्तते इति कृत्वा अग्रिमो ग्रन्थः। एवञ्च सत्कार्यवादसमर्थनाय अग्रिमो ग्रन्थः इति भाति। तत् सत्यमेव एकया दृष्ट्या सत्कार्यवादसमर्थनं क्रियते, परन्तु अधिकरणम् इदानीं मध्ये अकस्मात् सत्कार्यवादसमर्थनाय आगतम् इत्युक्ते असङ्गतं स्यात्। अतः सत्कार्यवादं समर्थयिष्यामि इति सूत्रकारस्य प्रवृत्तिर्न, किन्तु मिथ्यात्वलक्षणघटकं कार्यकारणयोस्तादात्म्यं समर्थयामि इत्येतदर्थं सूत्रकारः अग्रिमाणि सूत्राणि रचयति इति अवगन्तव्यम्। एवञ्च कार्यकारणयोः अनन्यत्वमात्रं न मिथ्यात्वं, किन्तु तत्तादात्म्यमपि। तत्तादात्म्यं तदनन्यत्वं द्वयं मिलित्वा वक्तव्यं। तच्च तादात्म्यम् आरोपितम् इति अन्यदेव। यतः
वास्तविकं तादात्म्यं साङ्ख्येन उच्यमानरीत्या नोच्यते। एवञ्च कार्यकारणयोः अनन्यत्वे अनन्यत्वेन सह तत् तादात्म्यं कारणतादात्म्यं यदा कार्ये निरूप्यते तदा किं भवति, तादात्म्यं नाम कादाचित्कं भवितुं नार्हति। इत्युक्ते तादात्म्यस्य उत्पत्तिः न वक्तुं शक्यते। ययोः तादात्म्यं भवति तादात्म्यं मध्यकाले उत्पद्यते इति न शक्यते। एवञ्च इदानीं यदि कार्यत्वेन अभिमतस्य पदार्थस्य कारणतादात्म्यमस्ति तर्हि उत्पत्तेः पूर्वमपि अवश्यमस्ति एव इति अङ्गीकर्तव्यं भवति। उत्पत्तेः पूर्वं तादात्म्यं नासीत्, उत्पत्त्यनन्तरं तादात्म्यम् उत्पन्नम् इत्यस्य वक्तुम् अशक्यत्वात् इदञ्च तादात्म्यम् उत्पत्तेः प्रागप्यस्ति इति आयाति। एवञ्च उत्पत्तेः प्रागप्यस्ति तर्हि कार्यस्य सूक्ष्मरूपेण उत्पत्तेः प्रागपि अवश्यं स्थितिर्वक्तव्या इति आयाति। तथा च सत्कार्यवाद एव अन्ततो गत्वा स्वीकृतो भवति इति। अपि च सत्कार्यवादस्वीकारोपि किं भवति, लिङ्क् गतम् अध्यारोपापवादन्यायः। अध्यारोपापवादन्यायेन नैयायिकैः समवायः स्वीक्रियते, तत् स्थाने अस्माभिः तादात्म्यम् इति अङ्गीक्रियते खलु। तर्हि घटस्य नाम तर्हि उत्पत्तेः प्रागपि तत्र समवायसम्बन्धेन घटः अस्ति इति तेनापि अङ्गीकर्तव्यं वा? किन्तु न अङ्गीकर्तव्यं। समवायस्थाने अङ्गीक्रियते अस्माभिः तादात्म्यम् इत्यस्य कोऽर्थः, समवायस्य यो यः स्वभावः सः सर्वोऽपि तादात्म्यस्य अस्ति इति न। तर्हि समवाये एव खलु स्वीकृतः स्यात्। यदि समवायस्य सर्वोऽपि स्वभावः तादात्म्यस्यापि अस्ति चेत् समवायः इत्येव वक्तव्यं, केवलं संज्ञामात्रं भिद्यते इति स्यात्। समवायस्तु भिन्नयोः सम्बन्धः, कार्यकारणयोः अत्यन्तं भेदं स्वीकृत्य एव समवायवादः तैः स्वीक्रियते। तैरपि सः समवायः उत्पद्यते इति न स्वीक्रियते, सः नित्य एव। परन्तु कारणकार्ययोः तात्कालिकः, उत्पत्तेः पूर्वं समवायो नास्ति, उत्पत्त्यनन्तरम् उत्पद्यमानं कार्यं समवैति इति स्वीक्रियते। उत्पत्त्यनन्तरमिति न, उत्पत्तिकाले एव समवायेन उत्पद्यते इति स्वीक्रियते। तत्र अनेके क्लेशाः भवन्ति। तत् केवलं बालानामेव रोचते, तत् विचार्यमाणे तत्र अनेके क्लेशाः भवन्ति। तत्प्रतियोगिकः समवायः नास्ति, एतदनुयोगिकः समवायः नास्ति इति तथा समर्थ्यते। एवं नित्यत्वं स्वीकृत्य, एवं तदेव नित्यत्वं स्वीकृत्य, स्वरूपेण नित्यत्वं स्वीकृत्य किञ्चित् औपाधिकम् अनित्यत्वं स्वीकुर्वन्ति। तत्सर्वमस्तु, क्लेशो नास्ति, परन्तु अत्यन्तभेदस्वीकारे अनेके क्लेशाः वर्तन्ते इति सत्कार्यवादी तत्र असत्कार्यवादं खण्डयति। अस्तु, मया किं वक्तुम् आरब्धम् इत्युक्ते, अध्यारोपापवादन्यायेन यदा प्रपञ्चस्य निषेधः कर्तव्यः, न तु एवमेव निषेधः कर्तव्यः। यदि अध्यारोपापवादन्यायम् अद्वारीकृत्य प्रपञ्चनिषेधः क्रियेत तदानीमेव अत्यन्तासत्त्वापत्तिः, अन्यत्र सत्त्वापत्तिर्वा भवेत्। द्वेधा दोषः, अत्यन्तासत्त्वापत्तिः अथवा अन्यत्र सत्त्वापत्तिः, ब्रह्मणः अन्यत्र प्रपञ्चसत्त्वम् इति आपद्येत। एतद्दोषद्वयवारणाय अध्यारोपापवादन्यायः आश्रयणीयः। सः न्यायः तं न्यायम् आश्रित्य यदा मिथ्यात्वं समर्थनीयं तदा सत्कार्यवादोऽपि स्वीकर्तव्य एव इति आयातं। तत्र केचन वदन्ति सत्कार्यवादः इति न, सत्कारणवादः इति वक्तव्यम् इति वेदान्तरीत्या। सम्यगेव, तत्र यतः साङ्ख्यैः सत्कार्यवादः उच्यते, अस्माभिस्तु सत्कारणवादः इति वक्तव्यम् इति। तेषां कः आशयः, कार्यं सत् इति अस्माकं मते नास्ति, कारणगतमेव सत्त्वं कार्ये प्रतीयते इति खलु अभिप्रायः इति। अतः सत्कारणवादः इति वक्तव्यम् इति। परन्तु मम किं भाति, एवं
शब्दपरिवर्तनस्य अपेक्षा नास्ति। यतोहि कार्यं सत् इति साङ्ख्याः केन अभिप्रायेण वदन्ति इत्युक्ते उत्पत्तेः पूर्वमपि कारणतादात्म्येन अस्ति इत्यभिप्रायेण वदन्ति। सूक्ष्मरूपेण उत्पत्तेः पूर्वमपि कार्यमस्ति। कार्यम् इदानीं सत् इत्यर्थे सत्कार्यवादः इति न। कार्यम् इदानीं सत् इति सत्कार्यवादिनाम् आशयश्चेत् सिद्धसाधनतापत्तिः। नैयायिकाः अपि तद् अङ्गीकुर्वन्त्येव। उत्पत्त्यनन्तरं कार्यं सत् इति विशिष्य वक्तव्यं नास्ति। तत् यदि अनुमानेन साध्यते तर्हि सिद्धसाधनमेव भविष्यति। नैयायिकानामपि तत्र सम्मतत्वात्। तस्मात् कार्यं सत् इति सत्कार्यवादं ये निरूपयन्ति तेषाम् आशयः कः? उत्पत्तेः पूर्वं सत् इति। उत्पत्तेः पूर्वं सत् इत्युक्ते अस्माकमपि तथैव उत्पत्तेः पूर्वं सत् इत्येव। एवञ्च शब्दपरिवर्तनं कर्तव्यम् इति नास्ति। उत्पत्तेः पूर्वं वा इदानीं वा विद्यमानं यत् सत्त्वं कार्यगततया प्रतीयमानं सत्त्वं तत् स्वतन्त्रं न, नाम कार्यगतं विशिष्य अन्यन्नास्ति, तत् कारणगतमेव सत्त्वं भासते इति अन्यो विषयः। सः अन्यो विषयः इति कृत्वा येनाभिप्रायेण सत्कार्यवादिनः सत्कार्यवादः इति शब्दं प्रयुञ्जते तं शब्दं तेनैव अभिप्रायेण वयमपि वक्तुं शक्नुमः। एवञ्च साङ्ख्यानां मते सत्कार्यवादः अस्माकं रीत्या तु सत्कारणवादः इति तत्पदं यदि परिवर्त्यते तर्हि अभिप्रायः अन्यः स्यात्। येनाभिप्रायेण साङ्ख्यः सत्कार्यमिति वदन्ति तस्मिन् स्थाने अस्माभिः सत्कारणम् इति वक्तव्यम् इत्युक्ते साङ्ख्येन उक्तः आशयः न स्वीकृतः इति स्यात्। तथा न वक्तव्यं। साङ्ख्येन उक्तः सः आशयः स्वीकृतः, तेन अन्यत् किञ्चित् अधिकं योजितं। किम् अधिकं योजितम् इत्युक्ते कार्यस्य यत् सत्त्वं तद् वास्तविकं न इति तावदेव। इति कृत्वा पदं परिवर्तनीयमिति नास्ति, सत्कार्यवादः इत्येव वक्तव्यं। कारणस्यैव वास्तविकं सत्त्वम् इति अन्यो विषयः इति इत्यन्यदेतत् इत्युच्यते खलु, तथा वक्तव्यं। सत्त्वं तु वस्तुतः कारणस्यैव स्वभावः, न तु कार्यस्य अतिरिक्तं सत्त्वम् इति नास्ति इति तु अन्यदेतत् इति वक्तव्यम्। एवञ्च सत्कार्यवादः इति सत्कार्यवादः एव तदेव। एतत् सर्वं मया किमर्थम् उच्यते इत्युक्ते मिथ्यात्ववादः खलु अन्ततो गत्वा प्रपञ्चस्य निषेधः एव क्रियते, मिथ्या इत्येव भवताम् अभिप्रायः। तर्हि सत्कार्यवादो वा भवतु असत्कार्यवादो वा भवतु तेन किम् इति न प्रष्टव्यं। महद्वैलक्षण्यमस्ति। असत्कार्यवादपक्षे स्थितश्चेत् प्रपञ्चस्य असत्त्वमेव समर्थितं स्यात्, न तु मिथ्यात्वम्। एवञ्च मिथ्यात्वम् इति विशिष्य यः धर्मः समर्थनीयः प्रपञ्चस्य, तदर्थं तादात्म्यम् अवश्यं वक्तव्यम्। नो चेत् असत्त्वापरपर्यायं मिथ्यात्वम् इति स्यात्। शशशृङ्गादितुल्यत्वमेव व्यवस्थापितं स्यात्, तदयुक्तम्। अतः तद्वारणाय अनन्यत्वमात्रं न लक्षणे पर्याप्तं, किन्तु तदनन्यत्वे सति तत्तादात्म्यम् इति दलान्तरं योजनीयम्। एवञ्च यदि तत्तादात्म्यमिति दलान्तरं योजनीयं तस्य च योजितस्य तादात्म्यस्य कादाचित्कत्वाभावात् सार्वधिकत्वे वक्तव्ये। सार्वधिकत्वं नाम कोऽर्थः? यावत् कार्यकालस्थितिकत्वम् इति। कार्ये नष्टे पुनः तादात्म्यं तिष्ठति इति समवायवादिनामिव नावश्यकम्। समवायवादिनः किं कुर्वन्ति? कार्ये नष्टेपि समवायस्तिष्ठति अन्यत्र तिष्ठति इति वदन्ति। एतदस्माकं नावश्यकं। कार्ये नष्टे तादात्म्यमपि नश्यतु, परन्तु तादात्म्यम् उत्पद्यते इति न वक्तव्यम्, अनादित्वं वक्तव्यम्। अतः उत्पत्तेः पूर्वमपि इदं तादात्म्यम् अस्ति। लक्षणघटकं मिथ्यात्वलक्षणघटकं कारणतादात्म्यम् उत्पत्तेः पूर्वमपि अस्ति इति यदा आयाति तदानीं एवं तदानीमेव असत् विलक्षणं मिथ्यात्वं सिद्ध्यति, असत्त्वविलक्षणं मिथ्यात्वं सिद्ध्यति इति कृत्वा सत्कार्यवादम् आदायैव मिथ्यात्वं समर्थनीयम् इति एतदर्थम् अग्रिमो ग्रन्थः आरभ्यते। भावे चोपलब्धेः ग्रन्थस्तु अत्र भाष्यं तु कठिनं नास्ति, सुलभं वेगेन पठितुं शक्यते। सत्कार्यवादस्य तत्र साङ्ख्यकारिकादिकं यैः अभ्यस्तं तेषाम् इदं सुलभं वर्तते। इतश्च कारणादनन्यत्वं कार्यस्य
यत्कारणं भावे एव कारणस्य कार्यम् उपलभ्यते न अभावे तद्यथा सत्यां मृति घटः उपलभ्यते सत्सु च तन्तुषु पटः उपलभ्यते इति। कारणादनन्यत्वं कार्यस्य अनन्यत्वं वक्तव्यं कुतः यत् कारणं यस्मात् कारणात् यतः इत्यर्थः यत् कारणम् इत्यस्य यतः इत्यर्थः भावे एव कारणस्य कार्यम् उपलभ्यते कारणस्य भावे सत्येव कार्यम् उपलभ्यते। सूत्रकारे भाष्यकारेस्तु अनन्यत्वसमर्थनाय इत्येव सूत्रम् अवतारितं। पश्यन्तु कारणाद् अनन्यत्वं वक्तव्यं यदि अन्यत्वम् उच्यते तर्हि असतोपि अन्यत्वं स्यात् अन्यत्वमस्ति अन्यत्वेन अभावः अस्ति अतः अनन्यत्वं वक्तव्यम्। अनन्यत्वं अत्र व्यतिरेकेण अभावः इत्युक्तं खलु। इदानीम् अनन्यत्वम् इत्यस्य तादात्म्यमित्यप्यर्थं स्वीकृत्य योजनं सूत्रकारेण एक एव शब्दः प्रयुक्तः मया तत्र दलद्वयमस्ति इत्युक्तम्। इदानीं तदा भवद्भिः प्रष्टव्यं सूत्रकारेण किम् एकं दलं योजयितुं विस्मृतं वा इति। तथा न सूत्रकार एकेनैव शब्देन द्वयं विवक्षितवान्। एवञ्च इदानीम् अनन्यत्वमित्यस्य तादात्म्यमित्यर्थः स्वीकृतः कारणादनन्यत्वं कारणतादात्म्यम् इति। तस्यैव शब्दस्य आवृत्त्या अर्थद्वयम् अनन्यत्वं व्यतिरेकेण अभावः सः पूर्वमुक्तः अर्थः। इदानीम् अनन्यत्वं तादात्म्यम् इति। एवञ्च दलद्वयम् एकेन शब्देन सूत्रकारः सूचयति। एवं पर्याप्तं वा लक्षणकथनकाले सम्यक् वक्तव्यम् इति चेत् सूत्रकारः इदानीं मिथ्यात्वलक्षणं वक्तुं नागतवान् इति न विस्मर्तव्यं। लक्षणम् अस्माभिः तत्र सूत्रात् सङ्गृह्यते इत्येव। सूत्रकारस्तु मिथ्यात्वस्य लक्षणं वदिष्यामि इति आगतवान् न। तथा चेत् सूत्रकारः प्रष्टव्यः दलद्वये वक्तव्ये किं सूचयति इत्यादिकं युक्तं वा इति। अतः तथा न सूत्रकारस्तु मिथ्यात्वं व्युत्पादयितुम् आगतवान् तत्र हेतुं वदति अनन्यत्वादिति। एवञ्च हेतुपरं सूत्रम् अनन्यत्वादित्येव। तत्र अनन्यत्वम् इति अंशद्वयं सूचयति द्वेधा व्याख्यानं कृत्वा अस्माभिः ग्रहीतुं शक्यते। कारणादनन्यत्वं कार्यस्य यत्कारणं भावे एव कारणस्य कार्यम् उपलभ्यते न भावे कारणस्य भावे कारणे विद्यमाने एव कार्यम् उपलभ्यते कारणं विना कार्यं नोपलभ्यते इति तावदेव। कारणं विना कार्यं नोपलभ्यते इति कृत्वा अनन्यत्वम् अस्ति वा आगच्छति वा पश्यामः। तद्यथा सत्यां मृति घटः उपलभ्यते सत्सु च तन्तुषु पटः उपलभ्यते। अत्र कारणं विना कार्यं नास्ति इति सामान्यतः तत्र सहचारः उच्यते खलु। तन्न कारणं विना कार्यं न भवति इति तथा न। कार्यकाले कारणम् उपलभ्यते इति कारणस्य उपलब्धिं विना कार्यस्य उपलब्धिरेव नास्ति इति तथा अभिप्रायः। कार्यस्य उत्पत्तेः पूर्वं कारणम् अपेक्षते इति सामान्यतः अर्थो न। तर्हि तत्र असत्कार्यवादिनामपि इदं सम्मतं भवति। तथा न कारणस्य भावे एव कार्यम् उपलभ्यते इत्युक्ते कार्यं यदा यदा उपलभ्यते तदा कारणमपि उपलभ्यते इत्यर्थः। उत्पत्तेः पूर्वं कारणम् उपलभ्यते इत्यर्थो न। कारणं कार्यं यदा यदा उपलभ्यते यदा यदा कारणोपलब्धिः तदा यदा यदा कार्योपलब्धिः तदा तदा कारणोपलब्धिरप्यस्ति इति व्याप्तिं सूचयति। कारणस्य भावे एव कार्यम् उपलभ्यते न भावे इत्युक्ते तादृशं कारणं किं समवायिक नाम उपादानकारणमेव स्वीकर्तव्यं न तु निमित्तकारणं। दृष्टान्तं तदनुसारेण प्रदर्शयति। तद्यथा सत्यां मृति घटः उपलभ्यते सत्सु च तन्तुषु पटः उपलभ्यते। पश्यतु यदा घटः उपलभ्यते सत्यामेव मृदुपलब्धौ घटः उपलभ्यते इति निष्कृष्टः अर्थः। सत्सु च तन्तूपलब्धौ पटः उपलभ्यते तन्तूपलब्धिं विना पटोपलब्धिर्नास्ति इति। न च
नियमेन अन्यभावे अन्यस्य उपलब्धिर्दृष्टा। अनेन किं ज्ञायते इत्युक्ते अनयोः अनन्यत्वं ज्ञायते, कार्यकारणयोः अनन्यत्वं ज्ञायते, तादात्म्यं ज्ञायते। यदि अन्यत्वं स्यात् तर्हि नियमेन अन्यभावे अन्यस्य उपलब्धिः निरूपयितुं न शक्यते। कार्यकारणयोर्यदि अन्यत्वं स्यात् तर्हि पूर्वोक्ता व्याप्तिः न स्यात्। कुतः इति चेत् न हि अश्वो गोरन्यः सन् गोर्भावे एव उपलभ्यते, न हि उपलभ्यते इति। गवि उपलभ्यमानायां सत्यामेव अश्वः उपलभ्यते इति नास्ति। कुतो नास्ति? तयोर्भेदात्। अस्तु, तत्र कार्यकारणभावः एव नास्ति खलु गवाश्वयोः इति भवता प्रष्टुं शक्यते। तर्हि अग्रिमम् उदाहरणं, न च कुलालभावे एव घटः उपलभ्यते। अत्र कार्यकारणभावः वर्तते कुलालस्य घटं प्रति, तथापि कुलालघटयोः अनन्यत्वं नास्ति। कुतः? निमित्तकारणत्वात् कुलालस्य। एवञ्च निमित्तकारणमादाय इदं निरूपयितुं न शक्यते। निमित्तकारणकार्ययोः अनन्यत्वं नास्ति। अतः कुलालं विनापि घटस्य उपलब्धिर्भवति। सत्यपि निमित्तनैमित्तिकभावे अन्यत्वात्। एवञ्च निमित्तनैमित्तिकभावः न पर्याप्तः। निमित्तनैमित्तिकभावे सति अन्यत्वमेव भवति, न तु अनन्यत्वं। ननु अन्यस्य भावेपि अन्यस्य उपलब्धिर्नियता दृश्यते, यथा अग्निभावे एव धूमस्य इति। उपरि शङ्का क्रियते, भोः भवता उक्तं नियतोपलब्धिः ययोः तयोः अनन्यत्वम् इति भवता उक्तम्। एतद् असङ्गतं। ययोः नियता उपलब्धिरस्ति तयोः अनन्यत्वम् इति भवता यदुच्यते तदसङ्गतम्। एवं समर्थयितुं न शक्यते। यतः वह्निधूमयोर्मध्ये नियतोपलब्धिरस्ति, परन्तु अनन्यत्वं नास्ति। अनन्यत्वं नाम तादात्म्यं खलु विवक्षितं, तद् न वक्तुं शक्यते इति पृच्छति। ननु अन्यस्य भावे अपि अन्यस्य उपलब्धिर्नियता दृश्यते। नाम अन्यत्वे सत्यपि नियतोपलब्धिर्दृश्यते, यथा अग्निभावे एव धूमस्य इति। अग्निं विना धूमस्तु नोपलभ्यते। अग्निं विना धूमस्तु नोपलभ्यते। अग्नौ सत्येव धूमः उपलभ्यते इति कृत्वा धूमस्य अग्नि अनन्यत्वं वक्तुं शक्यते वा? न शक्यते। किन्तु अग्नि अन्यत्वमेव आगतं। तस्मात् भवता यदुक्तं तत् व्याहतं, नाम व्यभिचरितम् इति चेत् नेत्युच्यते। मध्ये एका कोटिः सिद्धान्तिनाम् एकदेशी वदति, नेत्युच्यते। तत्रापि उद्वापितेऽप्यग्नौ गोपालगुटिका आदिधारितस्य धूमस्य दृश्यमानत्वात्। आम्, एवं सिद्धान्ति एकदेशी इति नापेक्षते। उद्वापितेऽप्यग्नौ गोपालगुटिकादिधारितस्य धूमस्य दृश्यमानत्वात्। तत्र अग्निधूमयोः नियतोपलब्धिर्नास्ति इति वदति। अग्निसत्त्वे एव धूमः उपलभ्यते इति भवता उक्तं खलु। तथा न। यतः उद्वापितेऽप्यग्नौ कदाचित् धूमो दृश्यते। उद्वापितेऽप्यग्नौ निर्वापितेऽप्यग्नौ धूमः न दृश्यते वा? दृश्यते खलु। लोके अस्माभिः बहुत्र उपलभ्यते। सूक्ष्मरूपेण वह्निरस्ति इति वक्तव्यं। वह्निकणाः वा सन्ति इति वक्तव्यं। नापेक्षते। वह्निः सर्वथा नष्टश्चेदपि धूमः लब्धुं शक्यते। कथं तर्हि वह्निमान् धूमात् इति सद्धेतुं नास्ति वा? वह्निमान् धूमात् इति कथं सद्धेतुः इति तत्रैव उक्तं। किञ्चित् विशेषणविशिष्टस्य वह्नेः एव हेतुर्धूमः अयम्। अतः किञ्चित् विशेषणविशिष्ट एव धूमः वह्नेर्हेतुः, न तु केवलधूमः। केवलधूमः हेतुः यदा प्रयुज्यते धूमात् इत्येव उच्यते, परन्तु पक्षधर्मताज्ञाने विशेषः वक्तव्यः। कः विशेषः इत्युक्ते मुक्तावल्यामस्ति, अविच्छिन्नमूलां धूमरेखां पश्यन्। अविच्छिन्नमूला धूमरेखा यदा दृश्यते तदा एव वह्निरस्ति इति निर्णयः। नो चेत् वह्निः, तत्र एकं वदामि, धूमेन वह्न्यनुमानस्थले समकालीनवह्न्यनुमितिः इति नास्ति। पर्वतो वह्निमान् इत्येव खलु अनुमितिः। इदानीं वह्निमान् इत्यनुमितिरस्ति वा? भवता असद्धेतुः स्यात् इति उच्यते, तथा नास्ति।
वह्निः आसीत् एवमपि अनुमानं भवति खलु। अनुमितौ इदानीं वह्निमान् इति एतत् कालो न प्रविष्टः, पर्वतो वह्निमान् इत्येव, तत्र कथम् असद्धेतुत्वम्? इदानीं अतीतकालवह्निमान् अतीतकालधूमात् इति तथा उच्यते। तदेव यदि इदानीन्तनो वह्निः साधनीयः तर्हि विशिष्य हेतुर्निवेशनीयः इति। अविच्छिन्नमूलत्वविशिष्टधूमात् इति निवेशनीयम्, अन्यथा इदानीन्तनवह्निः साधयितुं न शक्यते। वह्निः साधयितुं शक्यते, सिद्ध्यन् वह्निः इदानीं न स्यात्, पूर्वं स्यात्, तावदेव। वह्निरस्ति, तत्र अस्ति इत्युक्ते आसीत्। वह्निमान् इति अनुमितिस्तु प्रामाणिकी एव, क्लेशो नास्ति। इदानीन्तनवह्निः साधनीयः भवता चेत् हेतौ विशेषः देयः, अन्यथा न शक्यते। एवञ्च सामान्यतः अत्र वह्नौ सत्येव उपलभ्यमाने एव धूमः उपलभ्यते इति नियमो नास्ति। सूक्ष्मरूपेणापि वह्निर्नास्ति चेदपि धूमः उपलब्धुं शक्यते। तस्य उदाहरणं दीयते गोपालघुटिकादौ गुटिकादिधारितस्य इत्यस्ति। अत्र गोपालघुटिका इति ज्ञायते वा? उत्तरदेशे अस्ति इति उच्यते, अस्माभिः न ज्ञायते। अत्र तथा शैत्यं नास्ति खलु। यदा अत्यन्तं शैत्यं भवति तत्र शैत्यवारणाय प्रकोष्ठं पिधाय तत्र घटे अग्निः स्थाप्यते, ततः धूमः आगच्छति। धूमेन प्रकोष्ठः सर्वोपि व्याप्तो भवति। वह्निस्तु यदा निर्वापितः तदानीमपि तत्र प्रकोष्ठे धूमस्तिष्ठति खलु। इदमेव अत्र उदाहरणम् उक्तं गोपालघुटिकादिधारितस्य। गोपालघुटिका इत्युक्ते तत् एकं व्यावहारिकपदं तावदेव। एवं शैत्यवारणाय यदा वह्निः स्थाप्यते सः गोपालघुटिका इत्युच्यते। अग्निं प्रज्वाल्य सम्यक् धूमं सम्पाद्य प्रकोष्ठं धूमेन पूर्णं कृत्वा अनन्तरम् अग्नेः निष्कासनं करोति। इदानीं प्रकोष्ठे धूमः केवलं तिष्ठति, वह्निर्नास्ति। एवं स्थितिः भवति। वह्निस्तु तथा सः घट एव नीतो भवति, तदानीमपि तत्र धूमस्तिष्ठति खलु। भवता सूक्ष्मरूपेण वह्निः स्यादित्युक्तं, तदपि नास्ति। यस्मिन् वह्नेः प्रज्वालनं कृतं तत् पात्रं घटो वा यत्किञ्चित् तद् अन्यत्र नीतं चेत् किमपि वह्निर्नास्ति, तत्र वह्नेः सम्बन्धः एव नास्ति। तथापि तत्र पूर्वम् उत्पन्नः धूमः तत्रैव तिष्ठति इति उपलभ्यते। तस्मात् भवता यदुक्तं तथा न इति। वह्निधूमयोर अनन्यत्वमेव, न अन्यत्वमेव। यतः वह्नौ निर्वापिते सत्यपि धूमः दृश्यते, अत एव। अथ धूमं कयाचित् अवस्थया विशिंश्यात् ईदृशो धूमः न असत्यग्नौ भवतीति। इदमेव इदानीम् अस्माभिः चिन्तिता खलु उपरि कोटिः, सा एव। धूमस्य किञ्चित् विशेषणं दीयताम्, अविच्छिन्नमूलत्वम् इति। तर्हि अविच्छिन्नमूलस्तु धूमः वह्निं विना न भवति किल, इदम् अङ्गीकर्तव्यम्। अविच्छिन्नमूलः धूमः वह्निं विना न भवति इति तु अवश्यम् अङ्गीकर्तव्यं भवति। तथा च किम् आयातं, वह्निं विना अविच्छिन्नमूलस्य धूमस्य उपलब्धिर्न भवति, वह्न्युपलब्धिं विना न भवति इति कृत्वा अविच्छिन्नमूलः धूमः अविच्छिन्नमूले धूमे वह्न्यनन्यत्वं स्यात् इत्यापत्तिः जाता। अथ धूमं कयाचिदवस्थया विशिंश्यात्। कयाचिदवस्थया, का अवस्था? अविच्छिन्नमूलत्वावस्था। तादृश अवस्थाविशेषविशिष्टः धूमः। एवं यदा विशेषणं दीयते तर्हि सः तादृशो धूमः असत्यग्नौ न भवति। तथा च तादृशो धूमः, विशेषणविशिष्टो धूमः वह्न्यपेक्षया अन्यो न इत्यायाति। तस्मात् भवदुक्तमसङ्गतम् इति पूर्वपक्षी पृच्छति। न एवमपि कश्चित् दोषः तद्भावानुरक्तां हि बुद्धिं कार्यकारणयोरनन्यत्वे हेतुं वयं वदामः। इदानीम् अस्माभिः तदनन्यत्वे हेतुत्वेन कार्यकारणयोरनन्यत्वे हेतुत्वेन यद् विवक्षितं तत् परिष्कुर्मः। किमुक्तम् अस्माभिः? तस्मिन् उपलभ्यमाने सत्येव एतदपि उपलभ्यते, तर्हि तयोरनन्यत्वम् इत्युक्तं। कारणे यस्मिन् पदार्थे उपलभ्यमाने सत्येव यदुपलभ्यते
तयोरनन्यत्वम् इत्युक्तं तत्र आपाततः श्रुत्वा भवता एतावत्पर्यन्तं पृष्टं तथा तस्य आपाततः अर्थो नास्ति किन्तु तद्भावानुरक्ता बुद्धिः विवक्षिता तस्मिन् उपलभ्यमाने सत्येव एतदुपलभ्यते इति सामान्यतः अर्थो न किन्तु कीदृशी उपलब्धिरत्र अपेक्षते इत्युक्ते उपलब्धौ विशेषणं दीयते तद्भावानुरक्ता उपलब्धिः एवञ्च तस्मिन् उपलभ्यमाने सत्येव तद्भावानुरक्तस्य अन्यस्य उपलब्धिः तद्भावानुरक्तस्य अन्यस्य उपलब्धिः यदि भवति तयोः उपलभ्यमानयोः पदार्थयोः तादात्म्यं पूर्वं तद् यस्मिन् उपलभ्यमाने सत्येव अन्यस्य उपलब्धिः इति तथा नोक्तं नाम यस्य विद्यमानत्वे सति अन्यस्य उपलब्धिः यस्य नियमेन विद्यमानत्वे सति अन्यस्य उपलब्धिः तथैव खलु उक्तं नियमेन अन्यभावे अन्यस्य उपलब्धिः दृष्टा इति अन्यस्य भावे इत्युक्ते केवलं भावः न विवक्षितः अन्यस्य उपलब्धिरेव विवक्षिता अन्यस्य उपलब्धिः इत्येव विवक्षितं तदा एव एतावान् प्रश्नः जातः अन्यस्य उपलब्धिं विनापि तर्हि धूमस्थले वह्निधूमस्थलेपि वह्न्युपलब्धिं विनापि धूमोपलब्धिः अस्ति तर्हि प्रश्नः न भवति खलु वह्न्युपलब्धिं विनापि धूमोपलब्धिरस्ति तदुपरि सत्यं तदुपरि अग्रे गतं खलु अग्रे गतम् एवं नाम अविच्छिन्नधूमोपलब्धिरपि अस्ति वह्न्युपलब्धिं विनापि न अविच्छिन्नमूलस्य इत्युक्तम् अविच्छिन्नमूलत्वं नाम किं यस्मात् धूमः प्रभवति ततः मूलविच्छेदो न स्यात् कुतश्चित् कारणविशेषात् धूमः आयाति इति उच्यते खलु तदेव मूलं तस्मात् तथा अपेक्षते प्रकोष्ठे सर्वत्र व्याप्य तिष्ठति इति तावन्मात्रेण अविच्छिन्नमूलत्वं न लभ्यते यस्मात् धूमः प्ररोहति उत्पद्यते ततः रेखारूपेण तस्य उपलब्धिरपेक्षते तथाविधा उपलब्धिः सर्वांशेन धूमस्य उपलब्धिः तथा आरम्भात् इदानीं किमुच्यते उपलब्धिः इत्युक्ते यथा कथञ्चित् उपलब्धिः अत्र न विवक्षिते किन्तु तद्भावानुरक्ता उपलब्धिः वक्तव्या तद्भावानुरक्ता उपलब्धिः इत्यस्य सामानाधिकरण्येन प्रतीतिः इत्यर्थः धूमत्वेन अत्र मृद्घटयोः विषये अनन्यत्वं वक्तव्यं घटे घटस्तु मृदि उपलभ्यमानायां सत्यामेव घटः उपलभ्यते इति पूर्वमुक्तं मृदि उपलभ्यमानायां सत्याम् इत्यस्य अर्थः कः मृत्वेन उपलभ्यमानायां घटे उपलभ्यमाने इत्युक्ते तस्य वाक्यस्य तत्र परिष्कारं कृत्वा योजनमिति मास्तु तेन विवक्षितांशं स्पष्टीकुर्मः तावदेव मृदि उपलभ्यमानायाम् एव घटः उपलभ्यते इति वाक्यं न परिष्कुर्मः तत् परित्यज्य किं कर्तव्यम् इत्युक्ते मृत्तादात्म्येन मृदुपरक्ता बुद्धिः घटे वर्तते इदमेव मृत्तादात्म्ये कारणं वक्ष्यामः मृत्तादात्म्यनिर्णये घटस्य मृदनन्यत्वनिर्णये को हेतुः इत्युक्ते मृदुपरक्ता बुद्धिरस्ति घटे मृत्वेन घटबुद्धिरस्ति घटेपि घटत्वं यथा प्रतीयते घटत्वसामानाधिकरणेन मृत्वं च प्रतीयते इति एवञ्च इयमेव मृदुपरक्ता बुद्धिः घटे अस्ति तदेव मृद्घटयोस्तादात्म्ये कारणं वदामः इदानीं वह्निधूमयोर्विषये क्लेशो नास्ति यतः भवदुक्तरीत्या अविच्छिन्नमूलो धूमः वह्नौ सत्येव उपलभ्यते परन्तु धूमस्तु वह्न्युपरक्ततया नोपलभ्यते धूमः अन्यः वह्निरन्यः इत्येव धूमस्तु वह्नित्वेन नोपलभ्यते खलु घटस्तु मृत्वेन उपलभ्यते इति यथा तथा धूमस्तु वह्नित्वेन नोपलभ्यते तस्मात् वह्निधूमयोस्तादात्म्यं न आपादनीयम् इति तद्भावानुरक्तां हि बुद्धिं कार्यकारणयोरनन्यत्वे हेतुं वदामः न च असौ अग्निधूमयोर्विद्यते इति सूत्रव्याख्यानं जातम् इतः परं प्रकारान्तरेण सूत्रव्याख्यानं न सूत्रस्यैव पाठान्तरम् उच्यते भावाच्चोपलब्धेरिति वा सूत्रम् इति पूर्वं भावे चोपलब्धे इति पठितम् अत्र अस्य सूत्रस्य पाठान्तरञ्च वर्तते भावाच्चोपलब्धेः इति सूत्रम् एवं भावाच्चोपलब्धे इति पक्षे कथं व्याख्यानं न केवलं शब्दादेव
कार्यकारणयोरनन्यत्वं प्रत्यक्षोपलब्धिभावाच्च तयोरनन्यत्वमित्यर्थः इति। कार्यकारणयोरनन्यत्वं केवलं श्रुतिबलादेव वयं समर्थयामः इति न, किन्तु न केवलं शब्दादेव। शब्दो नाम अत्र आरम्भणशब्दः, तदनन्यत्वम् आरम्भणशब्दादिभ्यः इत्युक्तं खलु। आरम्भणश्रुतिबलादेव वयं कार्यकारणयोरनन्यत्वं स्थापयामः इति न, किन्तु भावाच्च इत्युक्ते प्रत्यक्षोपलब्धिभावाच्च इति। प्रत्यक्षतः कार्यदशायां कारणतादात्म्यम् उपलभ्यते। मृद्घटः इति घटे उपलभ्यमाने मृत्तादात्म्यमपि तत्र उपलभ्यते इति कृत्वा प्रत्यक्षतः उपलभ्यते। प्रत्यक्षतः या उपलब्धिः प्रत्यक्षोपलब्धिः, तादृश उपलब्धेः सत्त्वादपि कार्यकारणयोरनन्यत्वमित्यर्थः। भवति हि प्रत्यक्षोपलब्धिः कार्यकारणयोरनन्यत्वे। तद्यथा तन्तुसंस्थाने पटे तन्तुव्यतिरेकेण पटो नाम कार्यं नैवोपलभ्यते, केवलास्तु तन्तवः आदानविदानवन्तः प्रत्यक्षमुपलभ्यन्ते, तथा तन्तुषु अंशुषु तदवयवाः अनया प्रत्यक्षोपलब्ध्या लोहितशुक्लकृष्णानि त्रीणि रूपाणि ततो वायुमात्रम् आकाशमात्रं चेत्यनुमेयं। ततः परं ब्रह्म एकमेव अद्वितीयं, तत्र सर्वप्रमाणानां निष्ठामवोचाम। किमुक्तं? तद्यथा तन्तुसंस्थाने पटे तन्तुव्यतिरेकेण पटो नाम कार्यं नैव उपलभ्यते। व्यतिरेकप्रदर्शितः तावदेव। तन्तुसंस्थाने पटे तन्तुव्यतिरेकेण, तन्तुं विहाय पटो नाम किञ्चित् नैव उपलभ्यते इत्युक्ते तन्तुत्वेनैव उपलभ्यते इति। पटे तन्तुत्वप्रतीतिरप्यस्ति, नास्ति वा? अवश्यमस्ति। आदानवितानवन्तस्तन्तव एव पटः इत्यस्ति। आदानवितानवन्तस्तन्तव एव पटः, तन्तवः पटः इति सामानाधिकरण्यप्रतीतिः। तर्हि पटे तन्तुत्वमपि प्रतीयते। अतः पटे तन्तुव्यतिरेकेण पटो नाम कार्यं नैव उपलभ्यते, केवलास्तु तन्तवः आदानविदानवन्तः प्रत्यक्षमुपलभ्यन्ते इति। पटो नाम किमुपलभ्यते? आदानविदानवन्तस्तन्तव एव पटशब्दवाच्याः उपलभ्यन्ते। आदानविदानवन्तस्तन्तव एव पटशब्दवाच्याः अस्माकम् उपलभ्यन्ते। ततो व्यतिरेकेण पटो नाम किञ्चित् द्रव्यान्तरम् उपलभ्यते वा? तन्तुपेक्षया व्यतिरेकेण किमपि अत्र नोपलभ्यते। तथा तन्तुषु अंशुषु तदवयवाः, सर्वत्र अवयवक्रमेण एवमेव वक्तव्यम्। मम अस्माभिः एवमुच्यते नूल् वेष्टि इति उच्यते। उच्यते, सम्यक्। भाषायामपि तथा प्रयोगः अस्ति। यथा मण्पाणै नाम मृद्घटः इति वत् नूल् वेष्टि। मण्पाणै सर्वं भाषायामपि तथैव योजनीयम्। अनया प्रत्यक्षोपलब्ध्या लोहितशुक्लकृष्णानि त्रीणि रूपाणि इत्येव सत्यम् इत्युक्तं। ततः वायुमात्रं, ततः आकाशमात्रं, ततः मायामात्रम्, एवम् अग्रे अग्रे गन्तव्यम्। अन्ततो गत्वा परं ब्रह्म एकमेव अद्वितीयं तिष्ठति। ततः तत्र सर्वप्रमाणानां निष्ठाम् अवोचाम। एकं परं ब्रह्म अन्ततो गत्वा लोहितशुक्लकृष्णानि इति एतत् किम्? अनया प्रत्यक्षोपलब्ध्या तत्र त्रीणि रूपाणि इत्येव सत्यम् इत्युक्तं खलु। तदर्थं तदुक्तं। यद् अग्ने रोहितं रूपं तदादाय उक्तं तावदेव। वायुमात्रम् आकाशमात्रं च इत्यनुमेति। कार्यापेक्षया कार्यस्य किं विनाशे कारणतादात्म्येन तिष्ठति इति। अस्तु, अद्य समापयामि एतावदेव। इतः अग्रिमं सूत्रम् इदानीं नास्ति।